आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। मातृश्री अनुवर्तते। नमस्काराः सर्वेभ्यः। उच्यते खलु? हरि ओं, श्रूयमाणं खलु आचार्य? श्रूयते। तर्हि अस्माभिः किं चिन्तनं कृतमासीत् इत्युक्ते सिद्धे शब्दार्थसम्बन्धे इत्यत्र यः सिद्धशब्दः सः मङ्गलार्थम् आचार्यैः पठितः इति दृष्टमस्माभिः। तत्र मङ्गलार्थम् इति वार्तिकमपि पठितम्। तत्र माङ्गलिकः आचार्यः महतः शास्त्रौघस्य मङ्गलार्थं सिद्धशब्दमादितः प्रयुङ्क्ते इत्यादिकं सर्वं पठितं। प्रदीपः तत्र वक्तव्यः आसीत्। मङ्गलं नाम किम् इति तत्र प्रदीपकारः वदति। मङ्गलम् इत्युक्ते अगर्हित अभीष्टार्थसिद्धिः इत्यर्थः। अगर्हितम् इत्युक्ते अनिन्द्यम् इत्यर्थः। तर्हि अगर्हिता अभीष्टार्थसिद्धिः एव मङ्गलम्। अगर्हिता इत्युक्ते अनिन्द्या, अभीष्टार्थसिद्धिः इत्युक्ते इष्टसिद्धिः। अनिन्द्या इष्टसिद्धिरेव मङ्गलम् इति उच्यते इति प्रतिपकारः वदति। सम्यक् वा? तर्हि एतादृशं यत् अनिन्द्या एतादृशी या अनिन्द्या इष्टार्थसिद्धिः वर्तते तद् प्रयोजनम् आचार्यस्य अस्ति। अतः आचार्यः किं करोति? आदितः तत्र मङ्गलार्थं सिद्धशब्दं पठति इत्यर्थः। एतादृशं प्रयोजनम् अस्य आचार्यस्य अस्ति इति सः आचार्यः माङ्गलिकः इति उच्यते। सम्यक् वा? पतञ्जलिः इत्यर्थः। अनिन्द्या अभिष्टार्थसिद्धिः एव मङ्गलम्। तादृशं मङ्गलमेव प्रयोजनम् अस्य आचार्यस्य इति सः आचार्यः माङ्गलिकः इति उच्यते। सम्यक् वा? तत्र मूले मङ्गलादीनि शास्त्राणि प्रथन्ते इति उक्तम्। प्रथन्ते इत्यस्य कः अर्थः इति तत्र प्रतिपकारः वदति। अध्ययनस्य अविच्छे तत्र प्रथन्ते इत्यस्य अर्थः कः उक्तः आसीत्? कीर्तिं प्राप्नुवन्ति, प्रसिद्धिं प्राप्नुवन्ति इत्यर्थः उक्तः आसीत्। तत् कथम् इदानीं तत्र सः नाम कीर्तिः वा अथवा तु प्रसिद्धिर्वा कथं प्राप्यते इति चेत् अध्ययनस्य अविच्छेदात्। मङ्गलं कृतमिति कृत्वा विघ्नादिकं सर्वं न आगच्छति, विघ्नानि न सन्ति इति कृत्वा तत्र अध्ययने विच्छेदादिकं नास्ति, अविच्छेदेन अध्ययनं भवति इति कृत्वा शास्त्राणि प्रथन्ते इत्युक्तम्। अग्रे वीरपुरुषाणि च भवन्ति इति द्वितीयं दलं तत्र प्रयुक्तम्। वीरपुरुषाणि इत्यस्य का विवक्षा इति चेत् कथं वीरपुरुषत्वम् इति चेत् अग्रे वदन्ति श्रोतॄणां परैः अपराजयात् वीरपुरुषत्वम् इत्यर्थः। इदं चिन्तनं कृतमस्ति। तृतीयं दलमस्ति आयुष्मत्पुरुषाणि इति। कथम् आयुष्मत्पुरुषाणि भवन्ति इति चेत् शास्त्रार्थानुष्ठाने धर्मोपचयात् आयुर्वर्धनात्। शास्त्राध्ययनेन शास्त्राणाम् अनुष्ठानेन धर्मस्य आधिक्यं भवति, धर्माधिक्येन आयुर्वर्धते इत्यर्थः। तृतीयं दलं च उक्तमासीत्, चतुर्थं दलं च उक्तमासीत् सिद्धार्थाः इति। कथं सिद्धिः इति चेत् अध्ययननिवृत्तिरेव तेषां सिद्धिः। अध्ययननिवृत्तिः इत्यस्य कः आशयः इत्युक्ते किं निश्चितार्थाः ते यदा भवन्ति तदा एव सिद्धिः। निश्चयः जातः चेत् ततः परं पुनः अध्ययनादिकं सर्वं नास्ति। सम्यक् वा? तर्हि निश्चितार्थः एव सिद्धिः। सा सिद्धिः यदा प्राप्यते तदा अध्ययनात् निवृत्तिर्भविष्यति। सम्यक् वा? तर्हि अध्ययननिवृत्तिरेव तेषां सिद्धिः, यैः शास्त्राध्ययनं क्रियते तेषां। सम्यक् वा? एतत् सर्वमपि
प्राप्येत इत्येतदर्थम् आचार्यः किं करोति आदितः मङ्गलार्थं सिद्धशब्दं पठति इत्यर्थः। अवगतं वा? एवं श्रूयमाणं खलु सर्वेभ्यः? आम् आम् स्पष्टं वा तर्हि एतावत्? आम् स्पष्टं खलु? तर्हि अग्रे गच्छामः। तर्हि इदानीं किं जातम् इत्युक्ते मङ्गलार्थं किमपि प्रश्नम् सरस्वती भगिनी किञ्चित् म्यूट् मध्ये तिष्ठतु इति प्रार्थना। अग्रे इदानीं तर्हि किं सिद्धम् एतावता इत्युक्ते सिद्धशब्दः यः पठितः सः मङ्गलार्थं पठितः इति तावत्पर्यन्तं निर्णयः कृतः वर्तते। सम्यक् वा? पूर्वं पश्यन्तु आक्षेपः कृतः आसीत् यत् नित्यशब्दमेव पठामः तेनैव किं भविष्यति अत्र सन्ध्याः नास्ति इति कृत्वा नित्यशब्द पठनेन लाघवं सिद्ध्यति इति कृत्वा नित्यशब्दमेव पठामः इति उक्तमासीत्। स्मर्यते वा इदम्? आम्। तर्हि इदानीं तद्विषये वदन्ति नित्यशब्दः तत्र कुतः न पठितः। नित्यशब्दः यः वर्तते सः केवलं नित्यवाचि तावदेव न, अपि तु तस्य भिन्नार्थे अपि प्रयोगः दृश्यते। नित्यशब्दस्य आभिक्ष्ण्यम् इत्यपि एकः अर्थः वर्तते। आभिक्ष्ण्यं नाम किमिति ज्ञायते वा? एव। आभिक्ष्यं नाम पौनः पुण्यम् इत्यर्थः, पुनः पुनः इत्यर्थः वा? तर्हि एतादृश आभिक्ष्ण्यार्थं बोधयितुमपि नित्यशब्दस्य प्रयोगः दृश्यते। यदि वार्तिके सिद्ध इति शब्दस्य स्थाने नित्यशब्दः एव यदि पठ्यते स्म तर्हि तत्र आभिक्ष्ण्यार्थे ये शब्दाः सन्ति तेषाम् अपि अनेन अन्वाख्यानं क्रियमाणम् इत्यर्थः प्राप्यते स्म। अर्थात् नित्यशब्दः अपि केवलं नित्यार्थे तावदेव न आभिक्ष्ण्यार्थेऽपि वर्तते इति कृत्वा तत्रापि इदानीम् अस्माभिः व्याख्यानं कर्तव्यं भवति यत् प्रकृते तु नित्यशब्दः यः सः नित्यपर्यायवाची एव न तु आभिक्ष्ण्यार्थकः इति ज्ञापयितुं व्याख्यानतः विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति या परिभाषा वर्तते सा परिभाषा तु आश्रयणीया एव भवति स्म। सम्यक् वा? अतः आचार्यः किं चिन्तयति एतस्य नित्यशब्दस्य पठनेनापि कथञ्चित् व्याख्यानं तु कर्तव्यमेव भवति इत्यतः अहं किं करोमि मङ्गलार्थं सिद्धशब्दमेव आदितः पठामि तेन च नित्यार्थकः अयं सिद्धशब्दः इत्यपि अर्थः बोधयितुं शक्यते इति कृत्वा नित्यशब्दमेव पठामि इति चिन्तयित्वा क्षम्यतां सिद्धशब्दमेव पठामि इति चिन्तयित्वा आचार्यः सिद्धशब्दमेव पठति इत्यर्थः। सम्यक् वा? एकवारं पङ्क्तिं पठामि। अयं खलु नित्यशब्दः न अवश्यं कूटस्थेषु अविचालिषु भावेषु वर्तते। नित्यशब्दः यः अस्ति सः नित्येषु एव पदार्थेषु न प्रयुज्यते। किं तर्हि चेत् आभिक्ष्ण्येऽपि वर्तते। यथा उदाहरणं दर्शयति कथम् आभिक्ष्ण्ये वर्तते इत्युक्ते नित्यप्रहसितः नित्यप्रजल्पितः इति। तत्र कः अर्थः बहु पुनः पुनः हसति इत्यर्थे नित्यप्रहसितः इति प्रयोगः क्रियते। बहु जल्पनं करोति चेत् तदर्थे नित्यप्रजल्पितः इति प्रयोगः दृश्यते। तर्हि अत्र यः नित्यशब्दः पठितः सः आभिक्ष्ण्यार्थे पठितः वर्तते। तर्हि आभिक्ष्णे अपि नित्यशब्दस्य प्रयोगस्तु दृश्यते। सम्यक् वा? तर्हि इदानीं नित्यशब्दस्य अर्थद्वयम्, एकं तु नित्यार्थः इतोपि एकम् आभिक्ष्ण्यार्थः। तर्हि यदि नित्यशब्दः अत्र पठ्यते स्म तर्हि तदापि संशयः भवति स्म एव। कः संशयः इति चेत् अत्र नित्यशब्दः नित्यार्थकः वा आभिक्ष्ण्यार्थकः वा इति। अतः तत्संशयः अस्ति इति कृत्वा व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति इयं परिभाषा वक्तव्या भवति स्म। तया परिभाषया अत्र प्रकृते तु आभिक्ष्ण्यार्थः न स्वीक्रियते अपि तु नित्यार्थः एव स्वीक्रियते इति बोधनीयं भवति स्म। सम्यक् वा? कथमपि परिभाषायाः तु
आश्रयणं कर्तव्यमेव भवति स्म। तदेव वदति अग्रे, तद्यथा नित्यप्रहसितः नित्यप्रजल्पितः इति। यावता आभीक्ष्ण्येऽपि तत्राप्यनेनैव अर्थः स्यात्। केन इति परिभाषया। व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादिलक्षणमिति। पश्यति तु आचार्यः मङ्गलार्थश्चैव सिद्धशब्दः आदितः प्रयुक्तः भविष्यति। शक्ष्यामि च अनेन न शक्ष्यामि च एनं नित्यपर्यायवाचिनं वर्णयितुम् इति। अतः सिद्धशब्दः एव उपात्तः न नित्यशब्दः इत्यर्थः। अवगतं वा? आम्। स्पष्टं खलु? अग्रे प्रतिपकारः अस्मिन्नेव विषये वदति। अर्थात् यः नित्यशब्दः सः न नित्यार्थे केवलम् अपि तु आभीक्ष्ण्ये अर्थे अपि प्रयुज्यते इति खलु। आभीक्ष्ण्यार्थः अत्र स्वीक्रियते, तर्हि आभीक्ष्ण्यार्थे ये शब्दाः प्रयुज्यन्ते, ये तत्र आभीक्ष्ण्यार्थकाः आगोपालाङ्गनम् इत्यादयः केचन शब्दाः सन्ति, ते शब्दाः आभीक्ष्ण्यार्थे प्रयुज्यन्ते, तर्हि तेषामेव अनेन शास्त्रेण अन्वाख्यानं स्यात्। न तु तद्भिन्नाः ये विरलाः शब्दाः प्रयुज्यन्ते तेषाम् अन्वाख्यानं न स्यात्, अपि तु ये आभीक्ष्ण्यार्थे आगोपालाङ्गनम् इत्यादयः शब्दाः प्रयुज्यन्ते तेषामेव अन्वाख्यानम् अनेन क्रियमाणम् इति स्यात्। सम्यक् वा? परन्तु सः तु अर्थः न विवक्षितः अस्ति, यतः सर्वेषामपि शब्दानाम् अन्वाख्यानं व्याकरणशास्त्रेण क्रियते, न केवलम् आभीक्ष्ण्यार्थे विद्यमानानाम् एव। सम्यक् वा? अतः किं न कृतमस्ति अत्र, नित्यशब्दः न पठितः इत्यर्थः। इदानीम् आभीक्ष्ण्यम् इत्युक्ते तत्तु क्रियायां खलु। पौनःपुन्यं कस्मिन् विषये उच्यते? क्रियायां खलु पौनःपुन्यं भवितुमर्हति। तर्हि आभीक्ष्ण्यार्थः यः वर्तते सः यदि बोधनीयः, तर्हि इदानीं क्रियापदप्रयोगः तत्र स्यात्। क्रियापदप्रयोगाभावे आभीक्ष्ण्यार्थः बुध्यते वा? पुण्यं क्रियायां भवितुमर्हति। तर्हि आभीक्ष्ण्यं नाम पौनःपुन्यं। तर्हि आभीक्ष्ण्यार्थः यदि बोधनीयः तर्हि क्रियायोगः भवेत् खलु इति कदाचित् प्रश्नः स्यात्। क्रियापदं भवेत् खलु इति कदाचित् प्रश्नः भवेत्। अतः तत्र प्रतिपकारः वदति, क्रियापदप्रयोगेन एव आभीक्ष्ण्यार्थः नित्यशब्देन न बुध्यते। क्रियापदाभावे अपि नित्यार्थः आभीक्ष्ण्यार्थं वदति वा विनापि च क्रियापदम् आभीक्ष्ण्यार्थः नित्यशब्देन ज्ञाप्यते। तद्यथा उदाहरणसहितं सः दर्शयति। कथम् उदाहरणम् इति चेत्, आश्चर्यमनित्ये इति एकः प्रयोगः दृश्यते। एवमेव सूत्रमपि एकमस्ति। किं सूत्रं? नित्यवीप्सयोः इति सूत्रमस्ति। तत्र किं नित्य इति शब्दः यः अस्ति सः आभीक्ष्ण्यार्थकः। आभीक्ष्ण्ये वीप्सार्थे च तत्र किं कार्यं विधीयते नित्यवीप्सयोः इत्यनेन सूत्रेण। सम्यक् वा? तर्हि अत्र यः नित्यशब्दः पठितः सः आभीक्ष्ण्यार्थकः वर्तते, परन्तु तत्र पश्यन्तु क्रियापदं किमपि नास्ति। क्रियापदाभावेपि आभीक्ष्ण्यार्थः अत्र बुध्यते वा? तर्हि आभीक्ष्ण्यार्थः यदि बोधनीयः तर्हि तत्र क्रियापदं न अपेक्षितं। क्रियापदप्रयोगाभावेपि नित्यशब्देन आभीक्ष्ण्यार्थः उच्यते इत्यर्थः। तदेव प्रतिपकारः वदति, एकवारं पङ्क्तिं पठामि, नावश्यमिति। ततश्च आभीक्ष्ण्येन ये शब्दाः युज्यन्ते आगोपालाङ्गनं तेषामेव अन्वाख्यानं स्यात्। यदि नित्यशब्दः अत्र पठ्यते स्म तर्हि अविरलप्रयोगाणाम् आभीक्ष्ण्यार्थभिन्नाः ये शब्दाः सन्ति तेषां तु न स्यात् इत्यर्थः। विनापि च क्रियापदप्रयोगेण आभीक्ष्ण्यवृत्ति नित्यशब्दः प्रयुज्यते। अर्थात् क्रियापदं विनापि आभीक्ष्ण्यार्थकः यः नित्यशब्दः सः प्रयुज्यते इत्यर्थः। यथा आश्चर्यमनित्ये
नित्यवीप्सयोः इति उदाहरणद्वयं दर्शितम्। अत्र यः नित्यशब्दः वर्तते सः आभिक्ष्ण्यार्थकः, परन्तु तत्र उभयत्रापि क्रियापदं किमपि नास्ति। क्रियापदाभावेपि आभिक्ष्ण्यार्थकः नित्यशब्दः अत्र प्रयुज्यमानः वर्तते इत्यर्थः। तर्हि क्रियापदं विनापि आभिक्ष्ण्यार्थः नित्यशब्देन क्वचित् उच्यते इत्यर्थः अनेन ज्ञायते। सम्यक् वा? तर्हि यदि नित्यशब्दः पठ्यते स्म तर्हि तेन कदाचित् कः अर्थः प्राप्यते स्म? आभिक्ष्ण्यार्थकाः ये शब्दाः सन्ति तेषामेव अनेन अन्वाख्यानं क्रियमाणम् इत्यर्थः प्राप्यते स्म। तदर्थम् आचार्यः किं कुर्वन्ति इत्युक्ते सिद्धशब्दस्यैव प्रयोगं कुर्वन्ति, न तु नित्यशब्दस्य इत्यर्थः। अवगतं वा? भगिनी एकः प्रश्नः अस्ति। यङ् लुकन्तविषये नास्ति अत्र किमपि? कस्मिन् विषये? यङ् लुगन्त इत्युक्ते आभिक्ष्णे तत्र यङ् लुगन्तशब्दानां प्रयोजनं भवति न वा? तर्हि तस्य किमर्थम् तत्रैव उल्लेखः भवति इति नास्ति। आभिक्ष्ण्यार्थे यङ् लुगन्तानामेव प्रयोगः इति नास्ति, तद्भिन्नानामपि प्रयोगः भवितुमर्हति। तत्र प्रहसितः इति अस्ति। आम्, तत्तु सत्यं, परन्तु तस्य व्याकरणदृष्ट्या तस्य उल्लेखं किमर्थं नास्ति अत्र? वा तस्य न अवधारणम् एव अस्ति वा इदानीम् अत्र? चिन्तनमेव नास्ति। तेषामपि सर्वेषामपि शब्दानां ग्रहणं भवति अत्र। यङन्तानां, यङ् लुगन्तानां, निजन्तानां सर्वेषामपि शब्दानां विषये इदं चिन्तनं क्रियमाणमस्ति। ज्ञातं वा? अत्र उदाहरणं न दर्शितं स्यात् यङ् लुगन्तं, परन्तु इदानीं शब्दानाम् अनुशासनम् इत्यनेन तु सर्वेपि शब्दाः गृह्यन्ते। यङन्ताः वा भवन्तु, निजन्ताः वा भवन्तु, सन्नन्ताः वा भवन्तु, ये केऽपि शब्दाः अनेन गृह्यन्ते इदानीम्। अस्तु वा? एतावत् स्पष्टं खलु सर्वेषां कृतेपि? आम्। श्रूयते खलु? मम ध्वनिः श्रूयमाणा खलु? आं भगिनि, स्पष्टमस्ति। स्पष्टमस्ति खलु? तर्हि इतः परम् अग्रिमः विचारः। कः अग्रिमः विचारः इत्युक्ते, यदि स्मर्यते तर्हि पूर्वं यदा सिद्धे शब्दार्थसम्बन्धे इति इदं वार्तिकम् आरब्धं तदा अत्र एकः विग्रहः दर्शितः आसीत्। कः विग्रहः इति चेत् सिद्धे शब्दे अर्थे सम्बन्धे च इति एकः विग्रहः दर्शितः। समाहारद्वन्द्वः अत्र कृतः अस्ति। समाहारद्वन्द्वात् सप्तमी विभक्तिः। सप्तम्यां च कथं विग्रहः इत्येतत् सिद्धे शब्दे अर्थे सम्बन्धे च इति एकः विग्रहः अत्र दर्शितः। सम्यक् वा? इदं स्मर्यते वा? इदानीं तमंशमादाय चिन्तनं क्रियते। इतः परम् अग्रे पुनः किं चिन्तनम् इत्युक्ते, तत्र सिद्धे शब्दार्थसम्बन्धे इत्यत्र यः विग्रहः प्रदर्शितः, सिद्धे शब्दे अर्थे सम्बन्धे च इति विग्रहः, सः विग्रहः तस्मिन् पक्षे कृतः वर्तते। तस्मिन् पक्षे इत्यस्य आशयः व्यक्तिपक्षमादाय उच्यते वा जातिपक्षमादाय उच्यते वा इति प्रश्नः। वा किं कः प्रश्नः इत्युक्ते, सिद्धे शब्दार्थसम्बन्धे इति वार्तिके सिद्धे शब्दे अर्थे सम्बन्धे च इति यः विग्रहः स्वीकृतः वर्तते, सः विग्रहः कं पदार्थं मत्वा कृतः इति। कं पदार्थं मत्वा इत्युक्ते जातिं पदार्थं मत्वा सः विग्रहः वा अथवा तु व्यक्तिं पदार्थं मत्वा सः विग्रहः वा, तत्र प्रश्नः। पंक्तिं पठामि। अथ कं पुनः पदार्थं मत्वा एषः विग्रहः क्रियते। कः विग्रहः इति पठति अग्रे। सिद्धे शब्दे अर्थे सम्बन्धे च इति वा अयं विग्रहः यः सः जातिपक्षे उच्यते वा
अथवा तु व्यक्तिपक्षे उच्यते वा इति प्रश्नः। यतः अस्माभिः जातिपक्षः अपि स्वीक्रियते, व्यक्तिपक्षः अपि स्वीक्रियते वा, अतः अयं प्रश्नः, जातिपक्षमादाय अयं विग्रहः उच्यते वा अथवा तु व्यक्तिपक्षं वा इति चेत् तत्र समाधानं दीयते। अस्माभिः शब्दार्थसम्बन्धानां नित्यत्वं खलु ज्ञापनीयमस्ति। नित्यं पदार्थं मत्वा अयं विग्रहः कर्तव्यः। तर्हि जातिपक्षस्य नित्यत्वं वा व्यक्तिपक्षस्य नित्यत्वं वा, कस्य नित्यत्वं कस्य स्वीक्रियते? जातिः नित्या वा व्यक्तिः नित्या वा? जातिः। खलु जातिः नित्या इति कृत्वा तत्पक्षे अयं विग्रहः इति वदामः। आकृति इत्यस्य अर्थः जातिः इति। तर्हि अग्रे समाधानं अतः तदेव वदति, किमिति आकृतिमित्याह। आकृतिं पदार्थं मत्वा अयं विग्रहः क्रियते। किमर्थम्? आकृतिमेव पदार्थं मत्वा कुतः अयं विग्रहः, कुतः व्यक्तिं पदार्थं मत्वा न इति स्वयमेव पृच्छति। कुत एतत्? आकृतिर्हि नित्या द्रव्यमनित्यम्। आकृतिः नित्या इति कृत्वा नित्यपक्षे अयं विग्रहः, द्रव्यं तु अनित्यम् इत्यतः द्रव्यपक्षे अयं विग्रहः न इति समाधानं यच्छति वा। आकृतिः नित्या इति कृत्वा नित्ये आकृतिपक्षे सिद्धे शब्दार्थसम्बन्धे इति विग्रहम् आश्रित्य इदानीं शब्दार्थसम्बन्धानां नित्यत्वं प्रतिपाद्यते। कथं तेषां नित्यत्वम् इत्युक्ते आकृतिः नित्या इति कृत्वा शब्दस्यापि नित्यत्वम् अर्थस्यापि नित्यत्वं, तयोर्मध्ये विद्यमानः यः सम्बन्धः तस्यापि नित्यत्वम् इति आकृतिपक्षे त्रयाणामपि नित्यत्वं सिद्ध्यति शब्दार्थसम्बन्धानां। सम्यक् वा? अवगतं वा इदम्? अवगतम्। अवगतं खलु? यदि न ज्ञायते तर्हि प्रष्टुं शक्यते वा? तर्हि पश्यन्तु, अस्माभिः न केवलम् आकृतिपक्षः एव स्वीक्रियते, अपि तु व्यक्तिपक्षः इति पूर्वम् अस्माभिः प्रतिपादितं। वयं पक्षद्वयमपि वदामः इति, एवं खलु? तर्हि आकृतिपक्षे अयं विग्रहः अस्तु। भवद्भिः इदानीं पूर्वपक्षे आक्षेपं करोति, किमिति? भवद्भिः न केवलम् आकृतिपक्षः तावदेव स्वीक्रियते, अपि तु व्यक्तिपक्षः अपि स्वीक्रियते। तर्हि आकृतिपक्षे अयं विग्रहः सम्यक् अस्तु, व्यक्तिपक्षे इदानीं कथं तर्हि विग्रहं दर्शयन्ति? आक्षेपः। सम्यक् वा? अतः तदेव आक्षेपं पठति, अथ द्रव्ये पदार्थे कथं विग्रहः कर्तव्यः इति। यतः वयं द्रव्यपक्षमपि अर्थात् व्यक्तिपक्षमपि स्वीकुर्मः, तर्हि तत्रापि इदानीं विग्रहः तु वक्तव्यः एव। सम्यक् वा? तर्हि सः विग्रहः कथम् इदानीं? सिद्धे शब्दे अर्थे सम्बन्धे इति यः विग्रहः सः तु आकृतिपक्षे न व्यक्तिपक्षे इति एतावत्पर्यन्तं तत्र निर्णयः कृतः। द्रव्यपक्षे इदानीं कथं विग्रहः इति प्रश्नः। सम्यक् वा? अतः तत्र कथं विग्रहः इति समाधानं दीयते। पश्यन्तु, तत्र कश्चन लघुभेदः वर्तते। सिद्धे शब्दे अर्थसम्बन्धे इति द्रव्यपक्षे विग्रहः, व्यक्तिपक्षे कथं? सिद्धे शब्दे अर्थे सम्बन्धे इति विग्रहः, द्रव्यपक्षे सिद्धे शब्दे अर्थसम्बन्धे च इति विग्रहः। तत्र कः भेदः अस्ति इति ज्ञातं वा? कश्चन लघुभेदः अस्ति। च स्थापितं, च इति तत्र वर्णः आगच्छति। उभयत्रापि अस्ति। पश्यन्तु, सिद्धे शब्दे अर्थे सम्बन्धे च इति आकृतिपक्षे। सम्यक् वा? द्रव्यपक्षे कथं? सिद्धे शब्दे अर्थसम्बन्धे च इति अत्रापि अस्ति। तत् कश्चन भेदः अस्ति। शक्यते वा? कः भेदः इति ज्ञातुं शक्यते वा? न भगिनी, पुनः एकवारं वद। पश्यन्तु, आकृतिपक्षे सिद्धे शब्दे अर्थे सम्बन्धे च इति विग्रहः कृतः। सम्यक् वा? अत्र दृश्यमानमस्ति। सिद्धे शब्दे अर्थे सम्बन्धे च इति आकृतिपक्षे
द्रव्यपक्षे विग्रहः स्वीकृतः इति एतावत्पर्यन्तं खलु प्रतिपादितं। तदुपरि आक्षेपः कथः खलु पुनः तर्हि द्रव्यपक्षे कथं विग्रहः इति तस्य समाधानम् अत्र पठ्यते। पश्यन्तु कथं पठन्ति। सिद्धे शब्दे अर्थसम्बन्धे इति द्रव्यपक्षे विग्रहः उच्यमानः। तत्र अर्थे तत्र अर्थे इति विभिन्नरीत्या तत्र अर्थे इति सप्तमी इति स्वीकृतः, अत्र अर्थसम्बन्धे इति स्वीकृतः अस्ति। सम्यक् सम्यक्। अत्र अर्थसम्बन्धे इत्यनयोः सम्यक् एवमेवम् अर्थसम्बन्धे इत्यनयोर्मध्ये विशेषणविशेषभावः स्वीकृतः अस्ति वा। आकृतिपक्षे तु अर्थसम्बन्ध इति पृथक् पृथक् पदं पठितं वर्तते। अत्र द्रव्यपक्षे इदानीं किं क्रियते इत्युक्ते अर्थसम्बन्ध इत्यनयोर्मध्ये विशेषणविशेषभावमादाय वर्णनं क्रियते वा। परन्तु तेन किं भगिनी तत्र किं साध्यते इति वदामि अस्तु वा। वदामि तद्वदामि। पश्यन्तु इदानीं द्रव्यम् अनित्यं खलु, व्यक्तिः अनित्या खलु। सत्यम्। अनित्यम् इति कृत्वा इदानीं तर्हि किं शब्दार्थसम्बन्धानाम् अनित्यत्वं वा न। शब्दार्थसम्बन्धानां तु सर्वथा पक्षद्वयेपि नित्यत्वमेव वक्तव्यमस्ति खलु। व्यक्तिपक्षः वा भवतु व्यक्तिपक्षः वा भवतु, शब्दस्य तु सर्वदापि शब्दार्थसम्बन्धानां सर्वथा नित्यत्वमेव प्रतिपादनीयमस्ति अस्माभिः। नित्यत्वं प्रतिपादयितुम् अर्थसम्बन्धे इत्यत्र विशेषणविशेषभावः वक्तव्यः भवति। विशेषणविशेषभावमादाय अत्र किं क्रियते, नित्यत्वं प्रतिपाद्यते वा। किमर्थम् इति तद् कथम् इति अहं वदामि, परन्तु अत्र अर्थसम्बन्धी इत्यत्र अर्थशब्दः यः वर्तते सः सम्बन्धस्य विशेषणं भवति। अर्थशब्दः सम्बन्धस्य विशेषणं, सम्बन्धः विशेष्यं, सम्यक् वा। विशेषणविशेषभावमादाय अत्र शब्दार्थसम्बन्धानां नित्यत्वं प्रतिपाद्यते। तत् कथम् इति अहं विवरणं करोमि अग्रे। एतावत् ज्ञातं वा, एतावत् स्पष्टं वा? आम्। अयं भेदः अस्ति। पश्यन्तु पक्षद्वयेपि विग्रहे अयं भेदः अस्ति, लघुभेदः वा। यदि एतावत् ज्ञातं तर्हि ततः परम् अग्रिमं सुलभतया ज्ञातुं शक्यते। एतावत् यदि स्पष्टं, यदि अत्र प्रश्नाः सन्ति चेत् प्रष्टुं शक्यते, यदि नास्ति चेत् अद्य एतावदेव भवतु, अग्रिमं श्वः पश्यामः। भगिनी तत्र सिद्धे शब्दे अर्थे सम्बन्धे चेति इति यत् वाक्यमस्ति, तत्रापि अर्थे अपि च सम्बन्धे इत्यस्य इत्यनयोः तत्र विशेषणविशेष्यभावः तु अस्ति एव किल। तत्र विवक्षा नास्ति, परन्तु केवलम् अर्थमित्यपि स्वीकुर्मश्चेत् अर्थस्यापि स्वतः एव नित्यत्वम् अस्ति तत्र। अस्तु सम्बन्धमादाय अर्थस्य नित्यत्वं तत्र न उच्यते। अस्तु, स्वयमेव नित्यत्वं, स्वस्य अर्थस्य स्वयमेव नित्यत्वम् अस्ति। अत्र प्रकृते इदानीं द्रव्यपक्षे सम्बन्धमादाय अर्थस्य नित्यत्वं प्रतिपाद्यते। अस्तु अवगतं। तत्र सिद्धे शब्दे अर्थे अपि स्वीकुर्मश्चेत् तत्र अर्थसंयुक्तवाक्यम् अत्र तत्र सिद्धे शब्दे नैव द्रव्यविषये नित्यत्वं यत्र अस्ति, सिद्धे शब्दे अर्थे इति अस्तु अवगतं भगिनि, अवगतं, धन्यवादः। सर्वेषां कृतेपि यदि स्पष्टं, यदि प्रश्नाः न सन्ति चेत् अद्य एतावदेव भवतु, अग्रिमं श्वः पश्यामः। धन्यवादः भगिनि। अस्तु, मङ्गलश्लोकपुरस्सरं तत्र अद्यतनीयकक्षां समापयामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। अनेके धन्यवादाः।